अथ सांब शिव महिमा। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमाः तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथामितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा सांबः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमाः तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः सांबः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथामितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः सांबः शिवः प्रभो।
पुष्यरागोऽग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम् शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमाः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो पुष्यरागोऽग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन
मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो।
कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागो ग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नतः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथामितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागो ग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नतः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन
मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो।
कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नतः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नतः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन
मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः। यथा श्रेष्ठो मनुष्येषु ब्राह्मणो ब्रह्मवित्तमः तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। विद्या मध्ये यथा श्रेष्ठा वेदविद्या प्रकीर्तिता तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। गौरोत्तमा कामदोग्ध्री यथा सर्वचतुष्पदां तथा देवेषु सर्वेषु श्रेष्ठः साम्बः शिवः प्रभो। लोहमध्ये यथा श्रेष्ठं काञ्चनं सर्वकामदां तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। ऐरावतो यथा श्रेष्ठो गजेष्वमितविक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। हये पूज्यः सर्वः श्रेष्ठो यथा मितपराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा सर्वमृगश्रेष्ठः सिंहोल्लङ्घ्य पराक्रमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो।
कैलास सर्वलोकेषु यथा श्रेष्ठो नगोत्तमाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। पुष्यरागोऽग्रथा श्रेष्ठो रत्नेषु त्रिविधेष्वपि तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। समुद्रेषु यथा श्रेष्ठः क्षीराब्धिरमितप्रभाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। सिद्धानां कपिलः श्रेष्ठो यथा सिद्धाश्रयस्तथा तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथा चित्ररथः श्रेष्ठो गन्धर्वेषु बलोन्नताः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। यथागस्त्यो मुनिश्रेष्ठः सर्वदा शिवचिन्तकाः तथा सर्वेषु देवेषु श्रेष्ठः साम्बः शिवः प्रभो। शिवानध्यस्दिको देवाः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते न शिवेन समो देवः सत्यं सत्यं न संशयः सत्यं सत्यं पुनः सत्यम् उद्वृत्य भुजमुच्यते। शङ्करस्य प्रसादेन ज्ञानं भवति धीमताम् शङ्करस्य प्रसादेन मोक्षो भवति धीमताम्। शङ्करस्य सर्वभावेन शरण्यः शरणार्थिनां सेव्यः पूज्य सदा साम्बः समेषां प्रमादतः।